व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य द्वितीयाह्निकस्य व्याख्यानं चलति। तत्रापि तस्य भावस्त्वतलौ इति सूत्रस्य व्याख्यानं वर्तमानसमये चलति। पूर्वदिने कैयटस्य यद् व्याख्यानं वर्तते तस्मिन् विषये कश्चन विचारः जातः। तत्र केचित्तु इत्यादिना कस्यचित् अन्यस्य विचारं प्रकाश्य अनन्तरम् अन्ये तु इति विचारं तत्र उपन्यस्तवान् कैयटः। अन्ये तु संज्ञा संगिसंबंध इत्याहु इति तत्र पंक्तिः वर्तते। कुत्वम् इत्यादौ संज्ञारूपे संगिषु अध्यास्यते संज्ञारूपिषु अध्यस्ते प्रत्ययः अन्ये तु संज्ञा संगिसंबन्धः इत्याहु इति उक्तं वर्तते। अत्र नागेशः तत्र एतस्य व्याख्यानं कुर्वन् स्वकीयं मतं प्रस्तौति। कथयति शब्दार्थयो भेदवादि मते इदम्, अर्थात संज्ञा संगी विषये यत् कैयटः समाहितवान् यत् संज्ञा संगी विषये अत्र कुत्वम् इत्यादौ संज्ञा स्वरूपे संगिषु अध्यस्यते, संज्ञा स्वरूपे संगिषु अध्यस्यते इति अत्र कथितं वर्तते। अन्ये तु संज्ञा संगी संबन्धः इत्याहु। एतद् विषये नागेशः कथयति अयं विचारः शब्दार्थयोः भेदवादि मते वर्तते। यत् शब्दः अन्यः अर्थः अन्यः तयोः तादृशः कश्चन सम्बन्धः भेदसम्बन्धः वर्तते। यत्र शब्दार्थयोरभेदः वर्तते तत्र तु संज्ञासंगिसम्बन्धः न तथा भवितुमर्हति। वाचकत्वमेव सम्बन्धस्तज्ज्ञानात् वाचकत्वग्रहसम्भवः इति अरुचिः। अन्ये तु इत्यनेन का अरुचिः वर्तते कैयटस्य तद्विषये सूचयति। वाचकत्वमेव सम्बन्धः, अत्र सम्बन्धः कः? वाचकत्वमेव। वाचकत्व नाम वाच्यवाचकभावः खण्डोपाधिरूपः सः सम्बन्धः वर्तते। तत्र अयं वाच्यः अयं वाचकः एवं रूपेण ज्ञानो न भवति। यतो तत्र वाच्यता निरूपिता वाचकता, वाचकता निरूपिता वाच्यता एवं रूपेण कश्चन सम्बन्धः नास्ति। तत्र वाच्यवाचकभावः एकः खण्डोपाधिरूपः एव सम्बन्धः, अत एव वाचकत्वरूपः इति कथितं वर्तते। वाचकत्वमेव सम्बन्धः। तद्ज्ञानात् वाचकत्वग्रह असम्भवः
यदा तादृशं ज्ञानं न भवति तर्हि वाचकत्व संबंध ज्ञानमपि कथम् अनुभवतुमर्हति इत्येवम् अरुचिः वर्तते। नानात्वं सहत्वं यौगपद्यम् इत्यादौ नानाशब्दः असहभूते। अत्र नानात्वम् इत्यत्र नानाशब्दः असहभूते अर्थे वर्तते। सहत्वम् इत्यत्र सहशब्दः सहभूते वृत्तौ वर्तते। अतो असहादौ प्रत्ययः इति बोध्यम्। असहादौ अर्थात असहभूते सहभूते वृत्तौ वर्तते। अतः असहभावादौ प्रत्ययः बोध्यम्। एवंच यद ज्ञानार्थे शब्दस्य प्रवृत्तिः सः प्रत्ययार्थः। यद ज्ञानार्थे तस्य शब्दस्य प्रवृत्तिः भवति सः प्रत्ययार्थः भवति। सर्वत्र प्रकृतिः अर्थपरैव भवति। अर्थात अर्थमेव बोधयति प्रकृति। प्रवृत्ति निमित्तत्वेन च तच्छक्यम्। तच्छक्यं नाम अर्थः शक्यम्। प्रवृत्ति निमित्तत्वेन च तच्छक्यं नाम अर्थः शक्यम्। तर्हि बोधः कथं भवति? बोधस्तु समव्याहारात् विशिष्यैव। बोधः यः भवति समव्याहारात् उच्चारणात् विशिष्यैव अर्थ विशिष्टस्य शब्दस्यैव भवति। केवलं शब्दस्य केवलम् अर्थस्य वा बोधः न जायते। तथैव कथम एतादृशः बोधः भवति? तथैव अनुभवात्। अनुभवः तथैव वर्तते। यदि तदर्थ विशिष्टः शब्दः अत्र प्रत्यायते तदेव वार्तिक स्वारस्यमपि वर्तते। यद् वार्तिकं यस्य व्याख्यानं साम्प्रतं चलति सिद्धं तु यस्य गुणस्य भावात् द्रव्य शब्द निवेशः तदभिधाने तोतलौ इति शब्दस्य विचारः प्रचलति। तो तस्य वार्तिकस्यापि तादृशमेव स्वारस्यं वर्तते। अतः अत्र तोतल इत्यनेन ज्ञानं कस्य भवति? शक्यार्थतावच्छेदक धर्मस्य। शक्यः अर्थः तदवच्छेदकः ह्यः धर्मः। तो शक्यता तत्र शक्तता क्षम्यतां शक्ततावच्छेदकत्वञ्च त्वतलादि इत्यादि भवति। शक्ततावच्छेदकस्य बोधकं भवति त्व प्रत्ययः तल प्रत्ययः। यस्य शक्ति यस्य भवति पदं शक्तम् अर्थः शक्यः इति नियमः वर्तते। अग्रे तावत् प्रश्नः भवति। अत्र गुण विषये द्रव्य विषये चर्चा प्रचालिता वर्तते व्याख्यान विषये। तर्हि किं नाम द्रव्यं किं नाम गुणः इति जिज्ञासया अत्र भाष्यकारः कथयति किं पुनर्द्रव्यं के पुनर्गुणाः। तत्र गुणविषये कथयति शब्दस्पर्शरूपरसगन्धाः एते गुणाः वर्तन्ते। शब्दगुणकम् आकाशम् अतः शब्दो गुणः। स्पर्शगुणकः वायुः इति स्पर्शगुणः। रूपगुणकं तेजः इति तेजो गुणः। रसगुणकं जलम् इति रसः गुणः। गन्धगुणकः पृथिवी इति पृथ्वी गन्धगुणः। एते गुणाः सन्ति। ततोऽन्यत् सर्वं द्रव्यम्। ततोऽन्यत् सर्वं द्रव्यं वर्तते। अत्र कैयटः शब्दस्पर्शेत इति प्रतीकमादाय कथति एतच्च उपलक्षणम्। अर्थात एतेव गुणाः न सन्ति इतोप्यधिकाः गुणाः सन्ति। तो कथम एतेषामेव केवलं निर्देशः शब्दस्वरूपरसगन्धाः गुणाः इति कथनं कथं भगवतः भाष्यकारस्य वर्तते? उच्यते एतच्च उपलक्षणम्। पराश्रयस्य सर्वस्य भेदकस्य जात्यादेरिय गुणत्वेन अभिमतत्वात्। अर्थात
पराश्रयस्य सर्वस्य भेदकस्य पराश्रयः यः कश्चनपि भेदकः वर्तते जात्यादिः सर्वोऽपि गुणपदवाच्यः वर्तते। यः कश्चन भेदकः वर्तते, भेदकाः गुणाः कथ्यन्ते। तो पराश्रय सर्वस्य भेदकस्य जात्यादेरिः गुणत्वेन अभिमतत्वात् विशेषस्य सर्वनाम्ना प्रत्यवमृश्यस्य द्रव्येन अभिमतत्वात् विशेषस्य आश्रयणं यद् भवति विशेषस्य सर्वनाम्ना प्रत्यवमृश्यस्य सर्वनाम्ना तस्य परामर्शः भवति। तस्य ग्रहणं केन रूपेण ज्ञायते भवति? द्रव्यत्वेन अभिमतत्वात् द्रव्यत्वेन तेषां ज्ञानं भवति। अतएव अत्र उच्यते यथा शब्दादयः आश्रिताः संसर्गिणः गुण एव अन्योपि जात्याय धर्मो गुणः इति। संसर्गिणः गुणाः यथा यथा शब्दादयः आश्रिताः संसर्गिणः गुणाः एवं अन्योपि जात्याय धर्मः गुणः तथैव आश्रयणीयः इति कैयटः वदति। अत्र एतदुक्तं भवति तथा एतदुक्तं भवति यथा शब्दादयः आश्रिताः संसर्गिणः गुणाः एवं अन्योपि जात्यादि धर्मः गुणाः इति कथनं वर्तते यत् तद् विषये कैयटस्य कथनं वर्तते तद् विषये किमपि ततोन्यत् इति विषये अत्र नागेशः कथते प्रत्येकातिरिक्त समूह रूपम् इत्यर्थः। प्रत्येकातिरिक्त समूह रूपस्य ज्ञानं भवति। अग्रे तत्र भाष्यं वर्तते भवतु न भवतः गुणस्य ज्ञानं कारितं भवतः परन्तु द्रव्यं नाम किं पुनरन्यत शब्दादिभ्यः द्रव्यम् आहोषित अन्यत् शब्दस्पर्शरूपरसगन्धादिभ्यः भिन्नः भिन्नं यत्किञ्चिदपि वर्तते तदेव द्रव्यं वा आहुषित किंचित अन्यत् द्रव्यं भवति। एतस्य विषये भाष्यकारः कथते गुणस्य अयं भावात् द्रव्ये शब्दनिवेशं कुर्वन् ख्यापयति अन्य शब्दादिभ्यः द्रव्यमिति। गुणस्य अयं भावात् द्रव्ये शब्दनिवेशं कुर्वन् गुणस्य अयं भावात् अयम् इत्यर्थात् तात्विक भेदाभेद चिंता परिहारेण लोक प्रसिद्धं भेदम् आश्रित्य प्रत्ययार्थम् आचार्येण व्यवस्थापयामि। तो तत्र किं करणीयमस्ति? एतादृशं लक्षणम् एतस्य स्यात्। अन्यत शब्दादिभ्यः द्रव्यं नहि अन्यत् उपलभ्यते। अन्य शब्दादिभ्यो द्रव्य इति भवान् कथयति किन्तु अन्यत् शब्दादिभ्यः अनन्यत शब्दादिभ्यः द्रव्यम् अत्र प्राप्यते। अनन्यत् अर्थात् शब्दादिभ्यः अन्यत् द्रव्यं नास्ति नहि अन्यत् उपलभ्यते। पशो खल्वपि विशेषितस्य पर्णशते न्यस्तस्य नान्यत् शब्दादिभ्यः उपलभ्यते। अर्थात् पशोः खल्वपि विशेषितस्य पशोः अत्र किमस्ति? गुणस्य अयं भावात् द्रव्ये शब्दनिवेशं कुर्वन् व्याख्यायति अन्यत शब्दादिभ्यः द्रव्यं द्रव्यादि शब्दादिभ्यः अन्यत् द्रव्यं वर्तते। शब्दादयः तत्र गुणाः वर्तन्ते द्रव्येण तेषां ग्रहणं न भवितुमर्हति। अतः अन्यत् शब्दादिद्रव्यं
नहि अन्यत् उपलभ्यते पशो खल्व विशशितस्य पर्णसते न्यस्तस्य नान्यत् शब्दादिभ्यः उपलभ्यते। तो पशोः अत्र पशु शब्दः पशो खल्वपि उपलब्धि लक्षण प्राप्तस्य द्रव्यस्य अनुपलम्भात् अशत्व निश्चयः युक्तः इति भावः इति पशोः इति इत्यस्य अत्र व्याख्या विहिता वर्तते। अत्र पशोः खल्वपि विशशितस्य विशसित विशिष्टेण प्रशासितस्य इत्यर्थः। पर्णसते न्यस्तस्य न अन्यत् शब्दादिभ्यः उपलभ्यते अर्थात शब्द प्रयोगेण तस्य लाभः भवति। अत्र पर्णसते न्यस्तस्य इत्यस्य व्याख्यानम् अत्र कैयटः करोति। बहुधा विभक्तस्य इत्यर्थः। पर्णसते न्यस्तस्य बहुधा विभक्तस्य इति तस्य विषये लिखितमस्ति। एतेन भागानां परस्पर व्यवस्थानेन तो एवं बहुधा विभक्तस्य अर्थात एतेन भागानां परस्पराव्यवधानेन व्यवधानस्य अनुपलब्धि एवं अतएव अत्र एतस्य व्याख्यानं सम्यक्तया विदधाति कैयटः सः कथयति यत् परस्पराव्यवधाने व्यवधानस्य अनुपलब्धि कारणस्य अभावः प्रतिपादितः। परस्पराव्यवधानेन व्यवधानस्य अनुपलब्धि कारणस्य अभावः प्रतिपादितः। अत्र अनुपलब्धिरस्त्येव नहीं। ननु अवयव विभागात् संयोगादि निमित्तावयवि द्रव्यस्य विनाशात् उपालम्भः कथं स्यात्। अत्र यत् प्रतिपादयति अवयव विभागात् तु संयोग निमित्तावयव द्रव्यस्य विनाशात् अनुपलम्भः स्यात्। ननु अवयव विभागात् संयोग निमित्त अवयवी द्रव्यस्य विनाशात् तस्य अनुपलम्भः स्यात्। एवं तर्हि उपलब्धि लक्षण प्राप्तस्य सर्वदा अनुपलम्भादसत्व निश्चयः अस्तु। अर्थात अभावः वर्तते तावत् अत्र एवं अत्र प्रतिपादयति। एवं तर्हि उपलब्धि लक्षण प्राप्तस्य सर्वदा अनुपलम्भात् असत्व निश्चयः अस्तु इत्येवं व्याख्यानं वर्तते। अत्र नागेशभट्टः अत्र नूतनं न किमपि वक्ति एवमेव कथयति अनुपलब्धि प्रमाणमेव दृढयति पशोरिति। पशोरिति इति आगतं वर्तते। अत्र एतस्मिन् विषये अग्रे अत्र विचारः भवति अन्यत् शब्दादिभ्यः द्रव्यं शब्दादिभ्यः अन्यत् द्रव्यं भवति। तर्हि ज्ञानं कथं तस्य जायेत। तदा उच्यते तत्तु अनुमानगम्यम्।
अनुमानेन तस्य ज्ञानं भवति। कथम् अनुमानं भवति? यदा औषधि वनस्पतीनां वृद्धिहाशौ ज्योतिषां गतिः। औषधि वनस्पतीनां यत्र वृद्धि भवति ह्रासः भवति तत्र ज्योतिषां गतिरिति। अर्थात् यत्र प्रकाशादिकं सर्वं लभते तदा औषधीनां वनस्पतीनां वृद्धिर्भवति। यदा नोपलभ्यते सम्यक्तया तर्हि ह्रासः भवति। तो एवं अत्र अनुमानगम्यं शब्दादिद्रव्यम् अन्यत् उपलभ्यते। प्रश्नः भवति सः असौ अनुमानः कीदृशः? एतस्मिन् विषये उच्यते, भवान् कथयति अत्र अनुमानगम्यम् अत्र शब्दादिभ्यः अन्यत् द्रव्यं वर्तते। कः असौ अनुमानः? अनुमानः कीदृशः भवति? उच्यते इह समाने वर्ष्मणि परिणाहे च अन्यत् तुलाग्रं भवति लोहस्य अन्यत् कार्पाषाणं। यथा तत्र तुला भवति, यत्र तोल्यते सर्वं, तर्हि एकस्मिन् पक्षे तस्य किं भवति? समाने वर्ष्मणि परिणाहे अन्यत् तुलाग्रं भवति लोहस्य तुलाग्रं भवति येन तोल्यते। यथा तस्य बट्करा इति हिंदी भाषायाम् उच्यते। अन्यत् किं भवति? कार्पाषाणां तत्र स्वरूपं भवति। तो यत् कृतो विशेषस्तद्द्रव्यं, यत् कृतो विशेष अत्र परिमाणवाचके परिमाणेन लौह निर्मित तेन तत्र वस्तुना अत्र कार्पासानां तोलनं भवति। तेन यत् कृतो विशेषस्तद्द्रव्यम्। अतः अत्र एक सेटकं कार्पासम् एव रूपेण व्यवहारः भवति। तया कश्चित् स्पृशन्नेव छिन्नति। कश्चन एव भूतः केवलं तस्य दृष्ट्वा हस्ते तोलनं विधाय सः कथयति एक सेटात्मकम् एतत् द्रव्यं वर्तते। कश्चित् लम्बमानोऽपि न छिन्नति। कश्चित् लम्बमानः अपि वर्तते तथापि तस्य परिच्छेदनं न कर्तुं शक्नोति। तो यत् कृतः विशेषः तद्द्रव्यम्। तो यत्र यत् कृतः विशेषः अर्थात यत्र विशेषः क्रियते तद्द्रव्यं भवति। तथा कश्चित् एकेन प्रहारेण व्यपवर्गं करोति, कश्चित् द्वाभ्यामपि न करोति। यत् विशेषः तद्द्रव्यम्। यदा कश्चन एवं भूतः जनः तत्र एकेन प्रहारेण व्यपवर्गं करोति अर्थात व्यापादयति कमपि, तत्र हिंसकं जीवम् अथवा शत्रुं कश्चित् द्वाभ्यामपि प्रहाराभ्यां न किंचित् कर्तुम् अर्हति। अतः यत् कृतः विशेषः तद्द्रव्यम्। यत् कृतः विशेषः भवति तद्द्रव्यं भवति। अत्र व्यपवर्ग इति शब्दस्य विभागः इत्यर्थः वर्तते। अत्र एवं अत्र अनुमान शब्दो यत्र यस्य प्रयोगः अत्र वर्तते, यथा अत्र उक्तं वर्तते यत् तत्तु अनुमानगम्यम्। अत्र अनुमान शब्दस्य कः अर्थः? अनुमान प्रमाणं वा अर्थः कश्चन भिन्नो वा अर्थः वर्तते। तदा उच्यते अत्र अनुमान शब्दः तत्र अनुमान प्रमाणस्य बोधकः नास्ति, अपितु अत्र अनुमीयते अनेन इति अनुमानः हेतुः इत्यर्थः। अनुमीयते ज्ञायते अनेन इति अनुमानः हेतुः इति कैयटः तस्य स्वरूपमाह। एवमेव एतद्विषये विचारः कैयटस्य वर्तते। अस्मिन् विषयेऽपि नागेशः किञ्चित् सम्यक्तया विचारयति।
अत्र नागेश कथनम अतीव शोभनं वर्तते, अतः तस्य तत्रापि विचारः करणीयः भवति। अत्र यः विचारः अत्र कैयटेन उपस्थापितः अनुमानगम्यम् इति प्रतीकमादाय यद्यपि गुणव्यतिरिक्त द्रव्यवादिभिः प्रत्यक्ष प्रमाणग्राह्यं द्रव्यम् अभ्युपगतम्, गुण व्यतिरिक्त द्रव्यवादिभिः प्रत्यक्ष प्रमाणग्राह्यं द्रव्यम् अत्र स्वीकृतम्, रूपाद्यालंबन प्रत्यय विलक्षण पदार्थालंबन प्रत्ययोत्पादात् तथापि प्रत्यक्षे विप्रतिपन्नं प्रति साक्षिस्थानीय अनुमानोपन्यासः प्रत्यक्षालापिनं प्रति प्रत्यक्षपूर्वक अनुमानासंभवात् सामान्यतः दृष्टम अनुमानम उपन्यस्यते। अत्र सामान्यतो दृष्ट, इतः सामान्यतो दृष्टम इति प्रतीकमादाय अत्र नागेशः कथयति द्रव्यं गुणेभ्यः अन्यत् विशेषवत्वात्, यद्यतो विशेषवत् तत्ततोऽन्यत्, यथा लौह कर्पासे परस्परस्मात् इति अत्र सामान्यतो दृष्टानुमानस्य स्वरूपम् अत्र दत्तं वर्तते। द्रव्यं गुणेभ्यः अन्यत्, यत् द्रव्यं वर्तते तत् गुणेभ्यः अन्यत् वर्तते। कः हेतुः अत्र? हेतु भवति विशेषवत्वात्, तत्र विशेषवत्ता वर्तते। यद् यतः विशेषवत् तत्ततः अन्यत्, यद् यतः विशेषवत् भवति तत्ततः अन्यत् भवति। यथा लौहकार्पासे अत्र तो एवं अत्र यद्यतो विषय तत्तो अन्यत्, यथा लौहकार्पासे परस्परस्मात् अर्थात परस्पर भेदात्, यदि प्रत्येकं द्रव्यं द्रव्यत्वं स्यात् उच्छ्राय विस्तारयोः सामान्यतयोः साम्यात् तयोः एकत्वापत्या तुलाग्रादि विशेषानुपपत्तेः, प्रत्येकातिरिक्तस्य तत्तद् गुण विशेष घटित गुण समूह रूपस्य नाना गुरुत्वादिभिः अधिक गुरुत्वादिमत्वेन भाष्य प्रदर्शित विशेष सिद्धिः इत्येतदतिरिक्त समूह रूप द्रव्य सिद्धि इति भाष्याभिप्रायः इति नागेशः भाष्याभिप्रायम् अत्र प्रस्तौति। तात्पर्यं किमेतस्य? अत्र द्रव्यस्य अर्थात अद्रव द्रव्यस्य, यद् द्रव्यम् अद्रवं वर्तते, द्रवं नास्ति, तस्य परिमाणं यत् क्रियते उच्छ्राय विस्तार, उच्छ्राय विस्तारे, उच्छ्राय नाम तस्य भारः कीदृशः वर्तते, कियान् भारः तत्र अस्ति, विस्तारः नाम तत्र तस्य स्वरूपं, तत्स्वरूपस्य विस्तारः कीदृशः वर्तते, कियत् स्थानं व्याप्य तिष्ठति। अतः उच्छ्राय विस्तारयोः सामात्तयोः एकत्वापत्या तुलाग्रादि विशेषानुपपत्तेः प्रत्येकातिरिक्तस्य तद्गुण विशेष घटित गुण समूह रूपस्य। अत्र किमस्ति? प्रत्येकातिरिक्त तद्गुण विशेष घटित गुण समूह रूपस्य अत्र भिन्नता दृश्यते, विशेषत्वात्। अयं गुणः अस्मात् गुणात् भिन्नः, गुण विशेषात् एव रूपेण अपि तत्र व्यवहारः भवति।
नाना गुरुत्वादिभिः अधिक गुरुत्वादिमत्वेन भाष्य प्रदर्शित विशेष सिद्धिः इत्यतिरिक्त समूहक द्रव्य सिद्धि रित्यभिप्रायः। अर्थात नाना गुरुत्वादिभिः अधिक गुरुत्वादिमत्वेन भाष्य प्रदर्शित विशेष सिद्धिः इति अतिरिक्त समूह रूप द्रव्य सिद्धिः इत्य अभिप्राय तत्र भावाभिप्रायः तत्र जी। तो एवं एतद् विषये अत्र प्राधान्यं वर्तते विचारः कथम अत्र भेदः भवति। तो भेदः तदेव भेदः यत् तत्र नाना गुरुत्वादिभिः अधिक गुरुत्वत्वेन भाष्य प्रदर्शित विशेष सिद्धिः इति अतिरिक्त समूह रूपका द्रव्य सिद्धि रूप द्रव्य सिद्धि इति भाष्याभिप्राय। अग्रे तत्र भाष्यकार इति शब्दः तत्र समागतः कैयटग्रन्थे। एतस्मिन् विषये एव भाष्यकार वचनात् जातिरप्राणिनाम् इत्येकवद् भावः न भवति इति तत्र कैयटग्रन्थे आगतम्। तत्र भाष्यवचनात् इत्यस्य व्याख्यानं विदधाति अत्र भाष्यकार द्रव्य प्राधान्य विवक्षया यत्र द्रव्य प्राधान्य विवक्षा भवति तद्विषये अयं स्वरूपं वर्तते एतत् स्वरूपं वर्तते। कुड्यादीनाम् उपचयापचय पूर्वकः अत्र किमस्ति अत्रोच्यते द्रव्य प्राधान्य विवक्षया इत्याशयः भाष्यकार वचनात् यदि उक्तं वर्तते तत्र कथनं कथमस्ति। तो एवं अत्र द्रव्य प्राधान्य विवक्षया इत्युक्तमस्ति। तो एवं अग्रे तावदुच्यते कुड्यादीनाम् उपचारचय पूर्वकः पाठः अत्र विशेष पाठः भवति। ओषधीत्यादीनाम् इति अपपाठः अत्र पाठ विषये चिन्तनमस्ति। यथा अत्र पाठः अत्र कृतः वर्तते अत्र तस्मिन् विषये अत्र पाठभेद विषये कथनमस्ति। नागेशस्य तत्र कुड्यादीनाम् उपचापचय पूर्वकः इति पाठः वर्तते। कुड्यादीनाम् उपचापचय पूर्वकः पाठः इति उक्तं वर्तते। औषधि नाम यत्र उच्यते तत्र एवं एतस्मिन् विषये नागेशेनापि अत्र विचारः कृतः वर्तते। तेषां विपक्षत्वेन भाष्ये उपन्यासात् ये अश्वादिक्रियायाः प्रत्यक्षत्वं मन्यन्ते तन्मतेपि अनुमान विषयत्वं तत्र अश्वादीनां क्रियाणां वर्तते। ज्योतिषां गतेः इति तदुपन्यासः अन्यथा गतिः अपि तत्र अनुमानगम्या वर्तते। तो एवं प्रमाणवाच्यनुमान शब्दस्य नपुंसकत्वात् पुंस्त्वानुपत्तेराः अनुमीयते। यतो हि अनुमानमित्युच्यते अनुमीयते अनेन तत् अनुमानम्। अनुमान शब्दः अत्र अनुमीयते इति अनुमानम् सः नपुंसकः। अनुमन्यते इति अनुमानः अत्र घञ् प्रत्ययः। अनुमान शब्दः घञ् प्रत्ययान्तः पुल्लिङ्गः अनुमानः। अनुमीयते इति अनुमानः अनुमन्यते क्षम्यताम् अनुमन्यते इति अनुमानः। अनुमीयते अनुपूर्वक मा धातुः ल्युट् प्रत्ययः भवति तत् नपुंसकं वर्तते।
इति कथनस्य आशयः। एवं विधा अत्र चिन्तनमस्ति। अत्र पारिमाण्डल्यम् अर्थात् विस्तारः, एवं अग्रे वर्तते ननु तुलाग्रस्य भेदाभावात् आह नामोच्चारेति नमनोन्नम इति अत्र तात्पर्यं वर्तते। नामोन्नामेति नमनोन्नमनेत्यर्थः। अग्रे तावत् अत्र नामोन्नामेन नामोन्नाम इति यत् कथनं वर्तते नागेश ग्रन्थे, नामोन्नाम इत्यस्य किं तात्पर्यं वर्तते? तदुच्यते नामोन्नाम अर्थात् नमनोन्नमन, नमनोन्नमनम् इत्यर्थः, नमनोन्नमनम् इति वर्तते। गुरुत्वभेदात्, गुरुत्वभेदात् इति शब्दः वर्तते। गुरुत्वस्य च समवायिकारणत्वं करणं द्रव्यं। गुरुत्वस्य भारत्वस्य, गुरुः भारः, गुरुः आचार्यः नहीं, अत्र गुरु शब्दः भारबोधकः वर्तते। गुरुः भारः, तो गुरुत्वभेदात् भारभेदात् तद्भेदस्य भेदस्थामानाधिकरण्य करणभेदाधीनः। एवं अत्र विचारः प्रवर्तते। अग्रे तावत् अत्र विचार्यते नागेश भट्टेनैव गुरुत्वभेदादिति विषये यदागतम् अत्र गुरुत्वस्य च समवायिकारणत्वं द्रव्यम् इति रूपादि व्यतिरिक्त द्रव्य सिद्धि इति वर्तते। भाष्ये तत्र आगतमस्ति गुरुत्वभेदादिति विषये भाष्ये उक्तमस्ति यत् अत्र तथा कश्चित् स्पृशन्नेव छिन्नति कश्चित् लम्बमानोऽपि न छिन्नति यत्कृतो विशेषः तद्द्रव्यम्। अत्र तद्द्रव्यम् इति प्रतीकमादाय भाष्यस्य अत्र नागेशः वदति, अत्र वदन्ति एकं हि रूपादि समवायिकारणतैव द्रव्य सिद्धौ एतत्पर्यन्त धावन वैफल्यापत्तिः किंच व्यतिरिक्तस्य एक गुरुत्वाश्रयस्य तो एवं द्रव्या तत्र रूपादि समवायिकारणतैव द्रव्यादि सिद्धौ एतत्पर्यन्त धावन वैफल्यापत्ति किंच अतिरिक्तस्य एक गुरुत्वाश्रयस्य अभावेपि दशगुंजाभिः अल्पगुंजाभ्यः अधिकाभ्यश्च नामोनेक गुरुभैः अत्र नामोनेक गुरुत्वैरेव दृष्टः तद्वत् तत्रापि तैरेव द्रव्यानतिरिक्तैः तदुत्पत्तौ न तद्व्यतिरिक्त द्रव्य सिद्धौ इदं मानम्। अर्थात अतिरिक्तस्य एक गुरुत्वाश्रयस्य अभावे, गुरुत्वाश्रयस्य अभाव यदि वर्तते तथापि दशगुंजाभिः अल्पगुंजाभ्यः अधिकाभ्यः दशगुंजाभिः अल्पगुंजाभ्यः अधिकाभ्यः नामोन्नामः अनेक गुरुत्वैरेव दृष्टः अनेक गुरुत्वेन अनेक भारेण दृष्टः भवति तद्वत् तत्रापि तैरेव द्रव्यात्यतिरिक्तैः अत्र तदुत्पत्तौ
न तदरिक्त द्रव्यस्य सिद्धौ इदं भेदः। किन्तु अत्र किमस्ति, अत्र यत् अत्र अनेक गुरुत्वादिकं यद् दृष्टं वर्तते तद्वेव अत्रापि तैरेव द्रव्यात् निरिक्तैः तदुत्पत्तौ न तदरिक्त द्रव्य सिद्धौ इदं मानव। अर्थात द्रव्यात् निरिक्तैः तदुत्पत्तौ न तदरिक्त द्रव्य सिद्धौ मानव इत्यर्थः। किंचैवं पटादौ सूत्रादिभ्यः अधिक गुरुत्वाद्युपालब्धापत्तिः तस्मात् यत् कृतः विशेष इति भाष्यस्य कार्पाः तदधिक गुरुत्व समूह कृतः। किन्तु अत्र किमस्ति, कार्पासाः तदधिक गुरुत्व समूह कृतः विशेषः तत्समूहः द्रव्यम् एवं अत्र गुरुत्व द्रव्यत्व विषये अत्र चिन्तितमस्ति। तैः भाष्यस्य कर्पाशः तदधिक गुणत्व समुदाय कृतः विशेषः तत्समूहः द्रव्यम् इत्यक्षरार्थः। एवञ्च गुरुत्वाश्रयात् तो एवं अत्र उच्यते एवञ्च प्रत्येकं तुल्यन्यायात् रूपादि समूहः एव द्रव्यं प्रत्येकश्च गुणत्वम् इति द्रव्य गुणयोः अत्र किमस्ति, क्षम्यताम्, अत्र गुण तथा द्रव्य गुणयोः भेद सिद्ध प्रत्येकं च गुणत्वं वर्तते। अतः द्रव्य गुणयोः अत्र भेदः अस्ति। द्रव्यं तत्र भिन्नं गुणः च भिन्नः। तो अत्र भेद सिद्धौ प्रकृति प्रत्यार्थयोः भेदोपपत्ति प्रकृति प्रत्यार्थयोः भेदोपपत्ति भेद सिद्धि अत्र जायते। किंच तेषामेव प्रत्येकं द्रव्यत्वे अनेक द्रव्य प्रतीत्यापत्तिः सा प्रतीतिः या प्रत्यापत्तिः। तत्र एतस्मिन् विषये अयुत सिद्ध रूपादि परमाणु रूपावयवानुगतः समूहः द्रव्यम्। अत्र द्रव्यस्य परिभाषा अत्र क्रियते नागेशभट्टेन। अयुत सिद्ध रूपादि परमाणु रूपावयवानुगतः समूहः द्रव्यम् उच्यते। एवञ्च आयु तो एवं अत्रोच्यते यत अयुत सिद्ध रूपादि परमाणु रूपावयवानुगतः समूहः द्रव्यम् अतः वनादेः न द्रव्यत्वं स्पष्टं च स्त्रियाम् इति सूत्रे भाष्ये। अत्र एवमपि कश्चन विचारः वर्तते नागेशभट्टविहितः। स्त्रियाम् इति सूत्रे भाष्ये उक्तं द्रव्यं द्रव्ये च भवतः कः संकल्प संप्रत्ययः गुण समूहो द्रव्यम् इति। अत्र गुण समूहः द्रव्यम् अत्र तपर सूत्रे भाष्यकारेण उक्तः कंच प्रत्यवयवः गुणः
समुदायम इति, अर्थात तपर सूत्रे भाष्ये कम च प्रत्यय गुणः अत्र कश्च, तो एवं अत्र यत्र तपर सूत्रस्य भाष्यस्य विषये अत्र प्रददाति कैयटः नागेशभट्टः। स कं च प्रत्ययः कंच प्रति अवयवः गुणः तो उच्यते समुदायं प्रति अवयवः गुणः भवति। एवं अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।